दशकं नालु मधुखैठपवतं त्वं तामसि सुधरमादवाङ्गज श्यामारुचामोहनदाम्रलोचन एकार्णवेकोरनोत्सुकान्हरिं दैत्यौ च दौ स्मेरमुगीसमैक्षताः पच्यत्यजे बाहुरणं मुरारिना कृत्वा मधुश्रान्तिमवा अभ्येद्ययुद्धं कुरुते स्म कैटपः श्रान्ते च दस्मिन् कृता हवं मतुः एवं पर्यायतो वर्षसहस्रपञ्चकं क्लानिं विना च क्रदुरच्युदक्लमात् सुरौ जगादतौ श्रान्देन भीतेन च बालकेन च प्रभुभूमान्नैव करोति संयुकं मध्येरणं त्वौ कृदविश्रमौ युवाम् एकरों ये निरन्द्र निरन्तराहवम् ज्ञात्वा हरिं श्रान्दमुभौ वितूरतः सन्दस्तुधर्विश्रमसौख्यवांस्ततः त्वामेव दुष्टाभकृपातरङ्गिणीं सर्वेश्वरीं दैत्यजयाय मातवः देवी प्रसीदैश्चरणे जितोऽस्म्यहं दैत्य दैत्यत्वये ना च भवं जिहां सुनाः सर्वं कडाक्षैस्तव साध्यमत्र मां रक्षेदि वक्तारमबाक्षदाहरिं युत्तं कुरु त्वं जगितौ मया पृशं सम्मोहितौ वक्रतृसेध्ययं त्वया संजोदितो हृष्टमनामहार्णवे दस्तौ रणाय यदु च दानवयौ भूयोऽभिकुर्वन् रणमच्युदो हसन् कामातुरौधे मुकपद्मदर्शनात् तावागदुष्टोऽस्म्यदुलौ रणे त्वां तदाम्यगम्बां परमेशवाञ्छितं दाभू च दुर्वित्तिहरेण सखौ आवां तदा वस् तव वाञ्छितं वरं नासत्यवासौ स्व इधीरितो हरिस्त्वां संस्मरन् शत्रुजिगीषयाब्रवीत् मह्यं वरं यच्छदमध्य मे यतो बध्यौ युवां स्यादमिदीरिता दृष्ट्वा सुलीनं सकलं समुचतः स्त्वं सत्यवाङ्नौ जगिनिर्जले स्थले अस्त्वमित्यातृतवाङ्मुता हरिः सोरौ मृदामुन्नमिते जलोपरि कृत्वा रिनादच्छिरसि तदाचिन स्वच्छन्दमृत्युत्तवमायया हतौ सदा ममाम्बिके दैत्यौ हृदि स्तोत्र विवेकमातवः आभ्यां करोद्ये वरणं जय त्वयं दुह्यं महाकालि नमः प्रसीतमे श्रीमात्रे नमः दशगमञ्ज् स्त्युं स्युत् स्युत्यं न कथय जाता सुतेलामनुसप्तमस्य सम्प्राप्तिधोनेन मुनिर्वसिष्ठः शम्भोकडाक्षेन सुतां कुमारं चक्रे सकालेन बभूवराजा सुचुम्ननामा मृकया विहारी गदोहयारूढ इलावृदं सः प्राप्य सुदं श्रीत्वं बुनप्राप्य सुदम्भिमां चोर्व्रे पधिं बुद्रमसूदशैषा न्यवेदयत्सा गुरवे वसिष्ठषा गदाचिह्न जगुंस्त्वकामं तत्साधनार्थं हरमेव दध्यौ मुनिप्रसन्नस्तमुवाच शम्भुपो इलावृधं मां पुरुषप्रयातु प्रयादिसेत्योस्त्वभवा तदैवं मया निश्चितमेव सौम्य कौर्या प्रसादाय भवान् प्रियो मे न भक्षभेधोत्र ममास्ति गौरी भवां च दृप्तौ भवदां मदीयौ इतः परं दस्य मनोरबत्यं मासं भुम भुमान् वनिदास मासं एवं शिवोग्धेन मनोरबत्यं लप्त्वा स पुंस्त्वं धरणीं ससा स स हर्म्येषु निनायकालं जानो न चैनं नृपमप्यनन्द पुरुरवस्त्यात्मसुदोर्पयित्वा राज्यं विरक्तो वनमेत्यभूपः श्रीनारदात्लप्तनवर्णमन्त्रो भक्त्या स धत्यौ भवधारिणीं त्वां सिंहाधिरूढामरुणाब्जनेत्रां त्वां सुप्रसन्नामभिवीक्षणत्वा स्तुत्वा च भक्त्या लेभे दशायुज्यमवा शौर्यं न वीर्यं न च भौरुषं मे नैवास्ति दिदिक्षा मूढो न जानाम्यशुभं शुभं च देयं त्वया मे सुभमेव मातः पश्यानि मादप्रवरान् गुरुं स्थे मां सुपथा नयन्तु सत्सङ्गिदसिद्धवृद्धिर्भवानि ते देवि नमः प्रसीत ॐ श्रीमात्रे नमः दशगमारु व्यासनारदसमागमं त्वदिच्छया देवि पुलस् पुलस्तयवासा परासरात् विष्णुपुराणकर्तुः मुनेर्हरिर्लोकहिताय धीपात् यदा प्रदीभो जनिकृष्णनाम वेदं च दुर्दा विदधत् स कृष्ण त्वयि भाय व्यास इति प्रसिद्धः वेदान्तसूत्राणि पुराणजालं च महां मात्रा च संलालितमाश्रमान्ते पश्यन्नदन्यामनवत्यधां स्वां सपुत्रभाग्यादिशयं च तत्यौ सत्पुत्रलाभाय तवच्चिकीशिषु तीव्रं महामेरुसमीपमेत्य आराधनीयकयि दीक्षणं स सिन्धादुरो लोकगुरुस्थितोबोधीनारदस्तत्र समागतस्त्वत्कृपाकडाक्षाङ्कुरवन्महर्षिः अर्क्यादिसम्भोजित आसनस्थो व्यासेन भृष्टब्रहसन्निवाह किं चिन्तया कृष्णभजस्व देवीं कृपावतीवाञ्जितथा न दक्षा अहेतुरेषा खलु सर्वकेतुर्निरस्तसाम्यादिशया निरीहा सैषा महाशक्तिरिति प्रसिद्धा यथाञ्जया ब्रह्म रमेश रुद्राः ब्रह्माण्डसर्गस्थितिसंहृदि च कुर्वन्ति काले न च ते स्वतन्त्राः यस्या च ते शक्तिभिरेव सर्व कर्माणि कुर्वन्ति सुरासुरात्याह मृत्या मृगाकृष्णपदत्रिणश्च सक्तेर्विधै विधेया कैहाविधेयः प्रत्यक्षमुख्यै न स प्रमाणैर्येया त भोभिः कठिनैर्वृधैश्च न वेदशास्त्रात्यनेन साभि भक्तैव जान आदि भुमान महेशिम तामेव भक्त्या सततम् वजस्व सर्वार्थदं कृष्ण तवास्तु पत्रं इत्यु सुशि ब्रह्मसुते कदेश व्यासस्त भूर्तम किरिमारुroh इहामसि पर्यकुला चित्त वृद्धि पुरुम नपस्यामि महत्तमं च सन्मार्गतो मां नय विश्वमादः प्रसीदमे त्वां चरणं व्रजामि ॐ श्रीमात्रे नमः